ॐ नमो भगवते वासुदेवाय। अष्टमस्कन्धः अथ षोडशोऽध्यायः। श्रीशुक उवाच एवं पुत्रेषु नष्टेषु देवमातादितिस्तदा हृते त्रिविष्टपे दैत्यैः पर्यतप्यदनाथवत्। एकदा कश्यपस्तस्य आश्रमं भगवानगात् निरुत्सवं निरानन्दं समाधेर्विरतश्चिरात्। सपत्नीं दीनवदनां कृतासनपरिग्रहः सभाजितो यथा न्यायमिदमाह कुरुद्वः। अप्यभद्रं न विप्राणां भद्रे लोके धुनागतं न धर्मस्य न लोकस्य मृत्योश्छन्दानुवर्तिनः। अपि वा कुशलं किञ्चित् गृहेषु गृहमेधिनी धर्मस्यार्थस्य कामस्य यत्र योगो ह्ययोगिनाम्। अपि वा तिथयोऽभ्येत्य कुटुम्बासक्तया त्वया गृहादपूजिता याताः प्रत्युत्थानेन वा क्वचित्। गृहेषु येष्वतिथयो नार्चिताः सलिलैरपि यदि निर्यान्ति ते नूनं फेरुराजगृहोपमाः। अप्यग्नयस्तु वेलायां न हुता हविषा सति त्वयोद्विग्नधिया भद्रे प्रोषिते मयि करिहिचित्। यत्पूजया कामदुघान् याति लोकान् गृहान्वितः ब्राह्मणोऽग्निश्च वै विष्णोः सर्वदेवात्मनो मुखम्। अपि सर्वे कुशलिनस्तव पुत्रा मनस्विनी लक्षये स्वस्थमात्मानं भवत्या लक्षणैरहम्। अदितिरुवाच भद्रं द्विजगवां ब्रह्मन् धर्मस्यास्य जनस्य च त्रिवर्गस्य परं क्षेत्रं गृहमेधिन् गृहा इमे। अगनयो तिथयो भृत्या भिक्षवो ये च लिप्सवः सर्वं भगवतो ब्रह्मन् ननु ध्यानान्नरिष्यति। को नु मे भगवन् कामो न सम्पद्येत मानसः यस्या भवान् प्रजाध्यक्ष एवं धर्मान् प्रभासते। तवैव मारीच मनः शरीरजाः प्रजा इमाः सत्वरजस्तमोजुषः समो भवांस्तास्वसुरादिषु प्रभो तथापि भक्तं भजते महेश्वरः। तस्मादिश भजन्त्या मे श्रेयश्चिन्तय सुव्रत हृतश्रियो हृतस्थानान् सपत्नैः पाहि नः प्रभो। परैर्विवासिता साहं मग्ना व्यसनसागरे ऐश्वर्यं श्रीर्यशः स्थानं हृतानि प्रबलैर्मम। यथा तानि पुनः साधु प्रपद्येरन्ममात्मजाः तथा विधेहि कल्याणं धिया कल्याणकृत्तम। श्रीशुक उवाच एवमभ्यर्थितो दित्या कस्तामाह स्मयन्निव अहो मायाबलं विष्णोः स्नेहबद्धमिदं जगत्। क्व देहो भौतिको नात्मा क्व चात्मा प्रकृतेः परः कस्य के पतिपुत्राद्या मोह एव हि कारणम्। उपतिष्ठस्व पुरुषं भगवन्तं जनार्दनं
सर्वभूतगुहावासं वासुदेवं जगद्गुरुं। स विधास्यति ते कामान् हरिर्दीनानुकम्पनः अमोघा भगवद्भक्तिर्नेतरेति मतिर्मम। अदितिरुवाच केनाहं विधिना ब्रह्मन् नुपस्थास्ये जगत्पतिं यथा मे सत्यसङ्कल्पो विदध्यात् स मनोरथम्। आदिसत्त्वं द्विजश्रेष्ठ विधिं तदुपधावनम् आसुतुष्यति मे देवः सीदन्त्याः सह पुत्रकैः। कश्यप उवाच एतन्मे भगवान् पृष्टः प्रजाकामस्य पद्मजः यदा हते प्रवक्ष्यामि व्रतं केशवतोषणम्। फाल्गुनश्यामले पक्षे द्वादशाहं पयोव्रतः अर्चयेदरविन्दाक्षं भक्त्या परमयान्वितः सिनीवाल्यां मृदा लिप्य स्नायात् क्रोडविदीर्णया यदि लभ्येत वैश्रोतस्येतं मन्त्रमुदीरयेत्। त्वं देव्यादिवराहेण रसायाः स्थानमिच्छता उद्धृतासि नमस्तुभ्यं पाप्मानं मे प्रणाशय। निर्वर्तितात्मनियमो देवमर्चेत् समाहितः अर्चायां स्थण्डिले सूर्ये जले वह्नौ गुरावपि। नमस्तुभ्यं भगवते पुरुषाय महीयसे सर्वभूतनिवासाय वासुदेवाय साक्षिणे। नमो व्यक्ताय सूक्ष्माय प्रधानपुरुषाय च चतुर्विंशद्गुणज्ञाय गुणसङ्ख्यानहेतवे। नमो द्विशीर्ष्णे त्रिपदे चतुःशृङ्गाय तन्तवे सप्तहस्ताय यज्ञाय त्रयीविद्यात्मने नमः। नमः शिवाय रुद्राय नमः शक्तिधराय च सर्वविद्याधिपतये भूतानां पतये नमः। नमो हिरण्यगर्भाय प्राणाय जगदात्मने योगैश्वर्यशरीराय नमस्ते योगहेतवे। नमस्त आदिदेवाय साक्षिभूताय ते नमः। नारायणाय ऋषये नराय हरये नमः। नमो मरकतश्याम वपुषेऽधिगतश्रिये केशवाय नमस्तुभ्यं नमस्ते पीतवाससे। त्वं सर्ववरदः पुंसां वरेण्यवरदर्षभ अतस्ते श्रेयसे धीराः पादरेणुमुपासते। अन्ववर्तन्तयं देवाः श्रीश्च तत्पादपद्मयोः स्पृहयन्त इवामोदं भगवान् मे प्रसीदताम्। एतैर्मन्त्रैर्हृषीकेश मावाहनपुरस्कृतम् अर्चयेत् श्रद्धया युक्तः पाद्योपस्पर्शनादिभिः। अर्चित्वा गन्धमाल्याद्यैः पयसा स्नपयेद्विभुं वस्त्रोपवीताभरण पाद्योपस्पर्शनैस्ततः गन्धधूपादिभिश्चार्चेत् द्वादशाक्षरविद्यया। श्रितं पयसि नैवेद्यं शाल्यन्नं विभवे सति ससर्पिः सगुडं दत्त्वा जुहुयान्मूलविद्यया। निवेदितं तद्भक्ताय दद्याद्भुञ्जीत वा स्वयं दत्त्वा च मनमर्चित्वा
ताम्बूलं च निवेदयेत्। जपेदष्टोत्तरशतं स्तुतिभिः प्रभुं। कृत्वा प्रदक्षिणं भूमौ प्रणमेद्दण्डवन्मुदा। कृत्वा शिरसि तच्छेषां देवमुद्वासयेत्ततः। द्विवरान् भोजयेद्विप्रान् पायसेन यथोचितं। भुञ्जीत तैरनुज्ञातः शेषं श्रेष्ठः सभाजितैः। ब्रह्मचार्यथ तद्रात्र्यां स्वभूते प्रथमे हनि। स्नातः शुचिर्यथोक्तेन विधिना सुसमाहितः। पयसा स्नापयित्वार्चेत् यावद्व्रतसमापनं। पयोभक्षो व्रतमिदं चरेद्विष्णुर्वचनादृतः। पूर्ववज्जुहुयादग्निं ब्राह्मणाश्चापि भोजयेत्। एवं त्वहरः कुर्यात् द्वादशाहं पयोव्रतः। हरेराराधनं होममर्हणं द्विजतर्पणं। प्रतिपद्दिनमारभ्य यावच्छुक्लत्रयोदशि। ब्रह्मचर्यमधः स्वप्नं स्नानं त्रिसवणं चरेत्। वर्जयेदसदालापं भोगानुच्चावचांस्तथा। अहिंस्रः सर्वभूतानां वासुदेवपरायणः। त्रयोदश्यामथो विष्णोः स्नपनं पञ्चकैर्विभोः। कारयेच्छास्त्रदृष्टेन विधिना विधिकोविदैः। पूजां च महतीं कुर्याद् वित्तसाठ्यविवर्जितः। चरुं निरूप्य पयसि शिपिविष्टाय विष्णवे। श्रितेन तेन पुरुषं यजेत सुसमाहितः। नैवेद्यं चातिगुणवद् दद्यात् पुरुषतुष्टिदम्। आचार्यं ज्ञानसम्पन्नं वस्त्राभरणधेनुभिः। तोषयेद्ऋत्विजश्चैव तद्विद्याराधनं हरेः। भोजयेत्तान् गुणवता सदन्नेन शुचिस्मिते। अन्याश्च ब्राह्मणान् शक्त्या ये च तत्र समागताः। दक्षिणां गुरवे दद्या धृत्विग्भ्यश्च यथार्हतः। अन्नाद्येनाश्वपाकांश्च प्रीणयेत् समुपागतान्। भुक्तवत्सु च सर्वेषु दीनान्धकृपणेषु च। विष्णोस्तत्प्रीणनं विद्वान् भुञ्जीत सह बन्धुभिः। नृत्यवादित्रगीतैश्च स्तुतिभिः स्वस्तिवाचकैः। कारयेत्तत्कथाभिश्च पूजां भगवतोऽन्वहम्। एतत्पयोव्रतं नाम पुरुषाराधनं परं। पितामहेनाभिहितं मया ते समुदाहृतम्। त्वं चानेन महाभागे सम्यक् चीर्णेन केशवम्। आत्मना शुद्धभावेन नियतात्मा भजाव्ययम्। अयं वै सर्वयज्ञाख्यः सर्वव्रतमिति स्मृतं। तपः सारमिदं भद्रे दानं चेश्वरतर्पणम्। त एव नियमाः साक्षात् त एव च यमोत्तमाः। तपोदानं व्रतं यज्ञो येन तुष्यत्यधोक्षजः। तस्मादेतद्व्रतं भद्रे प्रयता श्रद्धया चर। भगवान् परितुष्टस्ते वरानासु विधास्यति। ओम जय जय श्रीमद्भागवते महापुराणे
पारमहंस्यां संहितायामष्टमस्कन्धे द्वितीयव्रतकथनं नाम षोडशोऽध्यायः। श्रीकृष्णार्पणमस्तु।